सत्याचार्यस्य गमने सदा चेत् मुक्तिदायकम् काशीक्षेत्रं प्रदेशः गौर्या मार्गे तु शङ्करः अन्तिवेशधरं दृष्ट्वा गच्छ गच्छ यतीशः ब्रवीद् शङ्करशोभचाण्डाला तं पुनः प्राणशङ्करम् अन्नमयात् अन्नमयम् अथवा चैतन्यमेव चैतन्यात् द्विजवर दूरीकर्तुं वाञ्छसि किं ब्रूहि गच्छ गच्छेति किं गङ्गाम्बुनिबिम्बिते अम्बरमणौ चाण्डालवाटीपयः पूरे सान्दरमस्ति काञ्चनकठी मृत्कुम्भयोर्वाम्बरे प्रत्यग्वस्तुनि निस्तरङ्गसहज आनन्दावबोधाम्बुदौ विप्रोऽयं श्वपचोऽयमित्यपि महान् खोऽयं बिभेदभ्रमः जागृत्स्वप्नसुषुप्तिषु स्फुटतरा या संवित् उज्जृम्भते या ब्रह्मादिपिपीलिकां ततनुषु प्रोता जगत्साक्षिणी सैवाहं न च दृश्यवस्त्वितिः दृढः प्रज्ञाति यस्यास्ति चेत् चाण्डालोऽस्तु सतुद्विजोऽस्तु गुरुरित्येषा मनीषा मम ब्रह्मैवाहमिदं जगच्छ सकलं चिन्मात्रविस्तारितं सर्वं चैतद् अविद्यया त्रिगुणया अशेषं मया कल्पितम् इत्थं यस्य दृढा मतिः सुखतरे नित्ये परे निर्मले चाण्डालोऽस्तु सतुद्विजोऽस्तु गुरुरित्येषा मनीषा मम शश्वन्नश्वरमेव विश्वमखिलं निश्चित्य वाचा गुरोः नित्यं ब्रह्म निरन्तरं विमृशतां निर्व्याजशान्तात्मना भूतं भावी च दुष्कृतं प्रदहता संविन्मये पावके प्रारब्धाय समर्पितं स्ववपुः गुरुरित्येषा मनीषा मम यातिर्यन्नरदेवताभिरहमित्यन्तः स्फुटा गृह्यते यद्भासा हृदयाक्षदेहविषया भान्ति स्वतोचेतनाः तां भास्यैः पिहितार्कमण्डलनिभां स्फूर्तिं सदा भावयन् योगी निर्वृतमानसः स गुरुरित्येषा मनीषा मम यत्सौख्याम्बुदिलेशलेशतैमे शक्रादयोर्निर्वृताः यच्चित्ते नितरां प्रशान्तकलने लब्ध्वा मुनिर्निर्वृताः यस्मिन्नित्यसुखाम्बुतौ खलितदी ब्रह्मैव न ब्रह्मवित् यः कश्चित् स सुरेन्द्रवन्दितपदौ नूनं मनीषा मम नूनं मनीषा मम हरि हरि इति श्रीशङ्कराचार्यविरचितं श्रीमनीषापञ्चकं सम्पूर्णम्। ॐ
हरिः ॐ।